सपीतवास्त्रम् शरशिरोहे क्षणम् स्थलकौस्तुभाश्रियम् नमामि विष्णु शिरसा चतुर्भुजम् ब्रह्मा मुरारी जनकात्मजाया आदायते नै वररहरं का आदायते नै वददाहलं का नामिदं ब्रां जलिरांजने स्थितासि आपां स्वरूप स्थितया त्वयेत अव्यायते कृष्णमलंग वीर्ये शानन्दमानन्दवने वसन् कन्दम् हृतपापवृन्दम् वाराणसीना समनाधनाथम् वाराणसीना समनाधनाथम् श्रीविश्वनाथम् शरणम् दे कर्पूर गौरं करुणावतारं संसार शारं भुजगेन्द्रहारं सदावसन्तं परमात्मने नमो नमः सर्वेभ्यो देवेभ्यो नमो नमः गणपत्यादिभ्यो शाम्भु सदाशिवपर्यन्त देवदेवताभ्यो नमो नमः अनन्तं समर्पयामि।